शनिवज्रपञ्जरकवचम् विनियोगाः। ॐ अस्य श्रीशैलेश्वरवज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुपछन्दः, श्रीशैलेश्वरः देवता, श्रीशैलेश्वरप्रीत्यर्थे जपे विनियोगः, ऋष्यादिन्यासः। शिरसि कश्यप ऋषये नमः, मुखे अनुष्टुपछन्दसे नमः, हृदि श्रीशैलेश्वरदेवताय नमः, सर्वाङ्गे श्रीशैलेश्वरप्रीत्यर्थे जपे विनियोगाय नमः। अथ ध्यानम्। नीलाम्बरो नीलवपू किरीटी घृतस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुता प्रसन्ना सदा मम स्याद्वरदा प्रशान्तः। ब्रह्म उवाच। शृणुध्वमुषया सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शैलेश्वरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशैलेश्वरा पातु भालं मे सूर्यनन्दना, नेत्रे छायात्मजा पातु पातु कर्णो यमानुजाः, नासां वैवस्वता पातु मुखं मे भास्करा सदा, स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजाः, स्कन्दो पातु शनिश्चैव करौ पातु शुभप्रदः, वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथाः, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथाः, उरुममान्तकाः पातु यमो जानुयुगं तथाः, पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिम्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनाः। फलश्रुतिः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं सौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्त दोषान्नाशयते सदा। जन्मलग्नास्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवच सम्पूर्णम्। हमारा ईश्वर अनुभूति चैनल का यह वीडियो आप सबको अच्छा लगा तो ज़रूर सब्सक्राइब, लाइक और शेयर करें और बेल आइकॉन प्रेस करें ताकि हमारे आने वाले सभी नए वीडियो का आप सबसे पहले आनंद ले सकें। धन्यवाद।